ओम नमो नारायणाय अष्टाक्षर महात्म्यम श्री सुक उवाच किं जपन्मुच्यते तात सततं विष्णु तत्परः संसार दुःखात् सर्वेषां हिताय वद मे पितः व्यास उवाच अष्टाक्षरं प्रवक्ष्यामि मन्त्राणां मन्त्रमुत्तमं यं जपन्मुच्यते मर्त्यो जन्म संसार बन्धनात् हृतपुण्डरीकमध्यस्थं शङ्खचक्रगदाधरं एकाग्रमनसा ध्यात्वा विष्णुं कुर्याज् जपं द्विजः एकान्ते निर्जनस्थाने विष्णवग्रे वा जलान्तिके जपेदष्टाक्षरं मन्त्रं चित्ते विष्णुं निधाय वै अष्टाक्षरस्य मन्त्रस्य ऋषिर्नारायणः स्वयं छन्दश्च दैवी गायत्री परमात्मा च देवता शुक्लवर्णं च ओंकारं नकारं रक्तमुच्यते मोकारं वर्णतः कृष्णं नाकारं रक्तमुच्यते राकारं कुंकुमाभं तु यकारं पीतमुच्यते ऋणाकारमञ्जनाभं तु यकारं बहुवर्णकम् ॐ नमो नारायणायेति मन्त्रः सर्वसाधकः भक्तानां जपतां तात स्वर्गमोक्षफलप्रदः वेदानां प्रणवेनैः स सिद्धो मन्त्रः सनातनः सर्वपापहरः श्रीमान् सर्वमन्त्रेषु चोत्तमः एनमष्टाक्षरं मन्त्रं जपन्नारायणं स्मरेत् सन्ध्यावशाने सततं सर्वपापैः प्रमुच्यते एष एव परो मन्त्र एष एव परं तपः एष एव परो मोक्ष एष स्वर्ग उदाहृतः सर्ववेदरहस्येभ्य सार एष समुद्धृतः विष्णुनां वैष्णवानां हि हिताय मनुजां पुरा एवं ज्ञात्वा ततो विप्रो ह्यष्टाक्षरमिमं स्मरेत् स्नात्वा शुचिः शुचौ देशे जपेत् पापविशुद्धये जपे दाने च होमे च गमने ध्यानपर्वसु जपेन्नारायणं मन्त्रं कर्म पूर्वे परे तथा जपेत् सहस्रं नियुतं शुचिर्भूत्वा समाहितः मासि मासि तु द्वादश्यां विष्णुभक्तो द्विजोत्तमः स्नात्वा शुचिर्जपेद्यस्तु नमो नारायणं सतं स गच्छेत् परमं देवं नारायणमनामयम् गन्धपुष्पादिभिर्विष्णुम् अनेनाराध्ययो जपेत् महापातकयुक्तोऽपि मुच्यते नात्र संशयः हृदि कृत्वा हरिं देवं मन्त्रमेनं तु यो जपेत् सर्वपापविशुद्धात्मा स गच्छेत् परमां गतिम् प्रथमेन तु लक्ष्येण आत्मशुद्धिर्भविष्यति
द्वितीयेन तु लक्ष्येण मनुसिद्धिम वाप्नुयात्, तृतीयेन तु लक्ष्येण स्वर्गलोकम वाप्नुयात्, चतुर्थेन तु लक्ष्येण हरेः सामीप्यम वाप्नुयात्, पञ्चमेन तु लक्ष्येण निर्मलं ज्ञानम वाप्नुयात्, तथा षष्ठेन लक्ष्येण भवेद् विष्णौ स्थिरा मतिः, सप्तमेन तु लक्ष्येण स्वरूपं प्रतिपद्यते, अष्टमेन तु लक्ष्येण निर्वाणम् अधिगच्छति, स्वस्वधर्म समायुक्तो जपं कुर्यात् द्विजोत्तमः, एतत् सिद्धिकरं मन्त्रम् अष्टाक्षरमतन्द्रितः, दुःस्वप्नासुरपैशाचा उरगा ब्रह्मराक्षसाः, जापिनं नोपसर्पन्ति चौरक्षुद्राधयस्तथा, एकाग्रमनसा व्यग्रो विष्णुभक्तो दृढव्रतः, जपेन्नारायणं मन्त्रम् एतन्मृत्युभयापहम्, मन्त्राणां परमो मन्त्रो देवतानां च दैवतम्, गुह्यानां परमं गुह्यम् ओंकाराद्यक्षराष्टकम्, आयुष्यं धनपुत्रंश्च पशुन् विद्यं महद्यशः, धर्मार्थकाममोक्षंश्च लभते च जपन्नरः, एतत् सत्यं च धर्म्यं च वेदश्रुतिनिदर्शनात्, एतत् सिद्धिकरं नृणां मन्त्ररूपं न संशयः, ऋषयः पितरो देवः सिद्धास्त्वासुरराक्षसाः, एतदेव परं जप्त्वा परं सिद्धिमितो गताः, ज्ञात्वा यस्त्वात्मनः कालं शास्त्रान्तरविधानतः, अन्तकाले जपन्नेति तद्विष्णोः परमं पदम्। नारायणाय नम इत्ययमेव सत्यम्, संसारघोरविषसंहरणाय मन्त्रः, शृण्वन्तु भव्यमतयो मुदितास्त्वरागा, उच्चैस्तरामुपदिशाम्यहमूर्ध्वबाहुः, भूत्वोर्ध्वबाहुरद्याहं सत्यपूर्वं ब्रवीम्यहं, हे पुत्र शिष्या शृणुतन मन्त्रोष्टाक्षरात् परः, सत्यं सत्यं पुनः सत्यं उत्क्षिप्य भुजमुच्यते, वेदाच्छास्त्रं परं नास्ति न देवः केशवात् परः, आलोच्य सर्वशास्त्राणि विचार्य च पुनः पुनः, इदमेकं सुनिष्पन्नं ध्येयो नारायणः सदा, इत्येतत् सकलं प्रोक्तं शिष्याणां तव पुण्यदं, कथाश्च विविधा प्रोक्ता मया भज जनार्दनम्, अष्टाक्षरमिमं मन्त्रं सर्वदुःख विनाशनम्, जपपुत्र महाबुद्धे यदि सिद्धिमभीप्ससि, इदं स्तवं व्यासमुखात्तु निःसृतं, सन्ध्यात्र ये पुरुषाः पठन्ति
ते धौत पांडुरपटा इव राजहंसाः संसार सागरमपेत भयास्तरन्ति। श्री नरसिंह पुराणे व्यासकृतं ओम नमो नारायणाय अष्टाक्षर महात्म्यं संपूर्णम्। ॐ नमो नारायणाय।